దేనికి డౌన్ ఉంటుంది మొత్తం Kind of business.
ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोदभिस्सेधातनग् स्वाहा गणपतिं हवामहे कविं कवीनामुपमश्रवस्त्रं ज्येष्ठराजं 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 ब्रह्मणस्पदान् श्रीरङ्गैस्तुष्टुवागुंसस्तनोभिः विषयमदेवहि धन्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ॐ मृतं वच्मि सत्यं वच्मि स्वाहा माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचारमवशिष्यं स्वाहा अवश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिदेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानोऽसि स्वाहा सर्वं जगदिदन्वत्तो जायते सर्वं जगदिदन्वत्तस्तिष्ठति सर्वं जगदिदन्वैरयमेष्यति सर्वं जगदिदन्वयप्रत्येति सम्भो विरापो निलो निलो नभः त्वं जन्मानिवापदानि स्वाहा मनत्रयाधीतः त्वमवस्थात्रयाधीतः त्वं देहत्रयाधीतः त्वं कालत्रयाधीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सुवरों स्वाहा अनादिं पूर्वमुच्चार्य वर्णादन्तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं तारेण रुग्धं हेतुत्तममनस्वरूपं ऋकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहितासन्धिः शैषा गणेशी विद्या कनकऋषिः निसुद्गायत्री छन्दः महागणपतिर्देवता ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धान्लिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात्वरम्
एवं ध्यायति यो नित्यं स योगी योगिनां वर स्वाहा व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये परवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये परवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये परवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये परवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये परवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये परवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ओम श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा చెప్పండి లక్ష్మీ గణపతయ ఇదం నమః చక్కగా రెండు చేతులు జోడించండి గణపతి స్వామి వారికి చక్కగా తాళాన్ని చెప్తారు ఇప్పుడు శ్రద్ధగా వింటూ ఉండండి ఓం వికటోత్కట సుందర దంతి ముఖం భుజగేంద్ర సుసర్పగదాభరణం గజనీల గజేంద్ర గణాధిపతిం ప్రణతోస్మి వినాయక హస్తిముఖం సురసుర గణపతి సుందర కేశం ఋషి గణపతి యజ్ఞ సమానం భవ భవ గణపతి పద్మ శరీరం జయ జయ గణపతి దివ్య నమస్తే గజముఖ భద్రం గిరిజాపుత్రం గణగుణమిత్రం గణపతి మిషప్రియం పరధృత పరశుంభం గణపాన్ కపలిత పద్మరుచిం సురపతి వంద్యం సుందర వృత్తం సురచిత మణిమకుటం ప్రణమత దేహం ప్రకటిత తాళం షడ్గిరితాళమిదం దత్త షడ్గిరితాళమిదం దత్త షడ్గిరితాళమిదం లంబోదర వర కుంజాసురకృత కుంకుమ వర్ణధరం శ్వేత శృంగం మోదగహస్తం ప్రీతి సఫలం నయనత్రయ వరనాగ విభూషిత నానా గణపతితం తన్నయనత్రయ వరనాగ విభూషిత నానా గణపతితం దత్తన్నానా గణపతితం దత్తన్నానా గణపతితం దత్తన్నానా గణపతితం ధవలిత జలధల ధవలిత చంద్రం ఫణిమణి కిరణ విభూషిత ఖడ్గం ధను ధను విషహర శూలక బాలం హర హర శివ శివ గణపతి భయం హర హర శివ శివ గణపతి భయం హర హర శివ శివ గణపతి భయం గజానన భగవాన్ కీ లక్ష్మీ గణపతి భగవాన్ కీ శిరస్సు ఉంచి లక్ష్మీ గణపతికి నమస్కారం చేయండి. తర్వాత ఇక్కడ నుంచి కూడా నవగ్రహ హవనసహిత సూర్యగ్రహాయ నమః స్వాహా సూర్యగ్రహాయ ఇదాన్నమాప్యాయ స్వసమేదుదే విశ్వదస్సోమవృష్ణియం భవావాచస్య సంగతే స్వాహా అప్సమే సోమ అప్రవేదంతర్విశ్వాని భేజజ అగ్నించ విశ్వసంభవావశ్చ విశ్వభేజజీ స్వాహా సలిలాని దక్షంతే
एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदेभ्यो मन् स्वाहा ॐ तदिशङ्खतुषारावं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं स्वाहा प्रत्यधिदेवता सहित चन्द्रग्रहाय स्वाहा चन्द्रग्रहाय इदं नमः मूर्धादिवः ककुत्पदे पृथिव्या अयम् अपागुं रेतागुं सिजन्मति स्वाहा शिवनामृतविभवान् रुक्षरा निवेशने यच्छानः शर्म सप्रधा स्वाहा क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि गामश्वं घोष इत्युवासनो मृडादीदृशे स्वाहा हरणे गर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्वाहा प्रत्यधिदेवता सहित अङ्गारकग्रहाय स्वाहा अङ्गारकग्रहाय इदं नमः अस्माग्ने प्रदजागृह्येनमिष्टापूर्ते सगं दृजयथामयं च पुनः कृन्वग्रस्त्वा पितरञ्जुबानमन्वादागं सीत्वयितन्तु मेतग्गस्वाहा इदं विष्णुर्वचक्रमे त्रेधान् दधे पदं समोढमस्य भागं सुरे स्वाहा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वात्यतिष्ठत्यशाङ्गलग्गस्वाहा प्रियङ्गुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वतमोपेतं तं बुधं प्रणमाम्यहं स्वाहा प्रत्यधिदेवता सहित बुधग्रहाय स्वाहा ग्रहाय इदं नमः बृहस्पते अतियदर्यो अर्हाद्युमद्विभादिकृतमज्जनेषु यद्वेदयच्छवधत्त प्रजा ततदस्मासुत्रविनन्देहि चित्रग्गस्वाहा ब्रह्मयज्ञानं मृदवं पुरस्ताद्दिशीमदस्सरुजो वेनहावः स बुद्धिया ममास्य विष्ठास्तदश्च यो निवसदश्च विभस्वाहा इन्द्रं वो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलस्वाहा देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं स्वाहा अधिदेवता प्रत्यधिदेवता सहित बृहस्पतिग्रहाय स्वाहा बृहस्पतिग्रहाय इदं नमः ॐ शुक्रन्ते अन्यद्य जतन्ते अन्यद्विषरूपे अहनि द्यौरिवासि विश्वाहि माया अवधिस्वधावो भद्राते पूषन्निहरातिरस्तु स्वाहा इन्द्राणि मासुनारिसु सुपत्नी महमश्रवं न यस्या अपरं च न जरसा परते पति स्वाहा परत्वयः पाहि सोमं यथा शार्जाते अपि वस्सुतस्य तव प्रणीते तव शूरशर्मन्नाभिवासन्ति कवयस्सु जग्गा स्वाहा हिमक्रन्दमृळानाभं दैत्यानां परमं गुरुं सर्वशाग्रहाय इदं नमः विरग्निभिस्करच्छन्नस्तवतु सूर्यः शम्बातो वात्वरपा अपश्रितः स्वाहा यमाय सोमगुं सुनुत यमाय जुहुता हविः यमगुं हयज्ञो गच्छत्यग्निदूतो अलङ्कृत स्वाहा प्रजापतेन त्वदेतान्यन्यो विश्वाजातानि परिदा बभूव यत्कामास्ते जुहुमस्तन्नो अस्तवयज्ञस्यामपतयोरयीनां स्वाहा नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं स्वाहा मङ्गलाय बुधाय च गुरुशुक्र शनिभ्यश्च राहवे केतवे नमः गटिमेलं स्वाहा आदित्यादिनवग्रह भगवान् की
शान्तिरस्तु तथास्तु तदंगा श्री सुब्रह्मण्येश्वर देवता प्रीत्यर्थम मूलमंत्र हवनं స్థాపిత మండప దేవతా హవనం కరిష్యే. ఇక్కడ నుంచి కూడా మనం ఆవాహన చేసినటువంటి దేవతలు అలాగే సుబ్రహ్మణ్యేశ్వర స్వామి మూలమంత్రం అన్ని కూడా వరుస క్రమంగా వస్తుంటాయి. స్వాహ అని వచ్చినప్పుడు మీరు వేస్తూ ఉండాలి శ్రద్ధగా. ఓం दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्नि स्वाहा. गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीद सादनग्ध स्वाहा. ॐ क्षेत्रस्य पतिना वयगुम्भितेनेव जयामसि नामश्वं पूजयित्वा सुनो मृडादीदृशे स्वाहा. स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वशी इन्द्रपुरहेतुनस्वस्तिदा भयङ्कर स्वाहा. ॐ आस्तोष्पदे प्रतिजानीहि यस्मान् स्वावेशो हनमेवो भवानः. यत्वेमहे प्रतितन्नो जुषस्वशन्नयेधि द्विपदे शञ्चतुष्पदे स्वाहा. ॐ योगे योगे तमस्तरं वाजे वाजे हवामहे भाय इन्द्रमूतये स्वाहा. ॐ आस्तोष्पदे प्रतिजानीहि यस्मान् स्वावेशो हनमेवो भवानः. यत्वेमहे प्रतितन्नो जुषस्वशन्नयेधि द्विपदे शञ्चतुष्पदे स्वाहा. आस्तोष्पदे षट्मजा गोधदाते दक्षीवैरन्वया गातुमद्याः. क्षेम उत योगे वरन्नो यूयं पाद स्वस्तिभिः सदा न स्वाहा. अमीवहावास्तोष्पदे विश्वारूपाण्याविशन्न सुषेव एधि न स्वाहा. क्षेत्रस्य पतिना वयगुम्हितेनेव जयामसि विश्वं पोषयित्वा सुनामृडादीदृशे स्वाहा. क्षेत्रस्य पते मधुमन्तपूर्मिं धेनुरिवपयो अस्मासु भुक्ष्वा मधुश्रुतं घृतमिव सुपूतमृतस्य न पतयो मृडयन्तु स्वाहा. ब्रह्मादेवानां पदवेः कवीनां शर्विप्राणां महिषो मृगाणां येनो वृद्धानाग पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. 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 विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय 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 विद्महे महादेवाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा. पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् स्वाहा.
गणेशाय विद्महे चक्षुश्रवणाय धीमहि तन्नः सर्पः प्रचोदयात् स्वाहा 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 गणेशाय विद्महे चक्षुश्रवणाय धीमहि तन्नः देवतेभ्यः सर्पेभ्यो नमः स्वाहा ये दूरोचने दिवो ये वासवर्गस्य रश्मिषु येषामकृतकृतन्तेभ्यः सर्पेभ्यो नमः स्वाहा ये वावनस्पति गुम्रणो एवावडेजुजेरदेभ्यः सर्पेभ्यो नमः स्वाहा ॐ निघश्वैरसमायुक्तैः कालैरहरित्वमापन्नैः इन्द्रागाहि सहस्रदेवो अग्निर्बिभ्राट्यवसरः वायुश्वेतशिखत्रिकः संवत्सरो विशोपर्णैः नित्यास्तेन्दुरास्तव सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यों स्वाहा सुब्रह्मण्याय इदं नमः सुब्रह्मण्येश्वर भगवान् की जय మళ్ళీ ఒక పిడికడ తీసుకోండి ఓం హం జూం సహ ఏదైనా తీసుకోవచ్చు ఏదైనా తీసుకోండి ఒక పిడికడు ఓం హం జూం సహ ఓం భూర్భువస్సవః త్ర్యంబకం యజామహే సుగంధం పుష్టివర్ధనం శ్రీమాన్ గోత్రః షడిశక్ల గోత్రోద్భవస్య ఆంజనేయుడుద్దానామధేయస్య ధర్మపత్న్యాః మంజులాన అందరు ఇట్లా చేతిలో పట్టుకోండి కుడి చేతి నిండుగా అది వదిలేసి తెల్లవారు పట్టుకోండి ఆంజనేయుడు నామధేయస్య ధర్మపత్న్యాః శ్రవణ నక్షత్రే మకర రాశి జాతవత్యాః ఉమాశ్రీ నామధేయస్య మృత్యోర్ముక్షేమామృతాత్ స్వాహా మహా మృత్యుంజయాయ ఇదం నమః అమృత మహా మృత్యుంజయ భగవాన్ కీ अस्माकमस्तु केवलः इन्द्रागसाङ्गागसायुधाय अत्रागच्छाय अग्निदोषवर्णीमहे होदारं विश्ववेदिसम् अस्के यज्ञस्य दुःकृतं भो अग्नि अत्रागच्छ इह तिष्ठन्नो पुष्पाण्डबलिं भुङ्क्ष्व यजमानस्य आयुकर्ता पुष्टिकर्ता तुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता कल्याणकर्ता आरोग्यकर्ता वरदो भव सुप्रीणातु यमागसोमकं श्रुतमागधोदाहरिः यमकं हयज्ञो गच्छतिग्निदूतो अरङ्कृतः इక్కడికి వచ్చేయండి भो यमा अत्रागच्छ इह तिष्ठन्नो यमः कूष्माण्डबलि आयुकर्ता पुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता कल्याणकर्ता आरोग्यकर्ता
వరదో భవ దక్షిణ దిగ్భాగే యమస్సు ప్రీణాతో యమ భగవానకి జయ. అగ్గిపెట్ట भोरैरति अत्रागच्छ यः तिष्ठन्नो एवं पुष्पाण्डबलिं भुङ्क्त्वा यजमानस्य आयुकर्ता कल्याणकर्ता आरोग्यकर्ता क्षेमकर्ता कल्याणकर्ता आरोग्यकर्ता वरदो भव वस्तुपतिभागे वर्णस्तु प्रीणातु नववायुर्देवतामादरद्भुता अवांस्कारणीमहे भोगायु अत्रागच्छ यः तिष्ठन्नो अन्नबलिं भुङ्क्त्वा यजमानस्य आयुकर्ता बलिं भुङ्क्त्वा यजमानस्य मम अनुकोंडि आयुकर्ता पुष्टिकर्ता दृष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता कल्याणकर्ता आरोग्यकर्ता वरदो भव अनेन ईशानः सुप्रीणातु अष्टदिक्पालक भगवान् की जय. इधर कालु చేతులు కడుక్కోండమ్మా. चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश द्वादश ॐ सप्तमे अग्ने समिधः सप्तजट्वा सप्तहृदय सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयो नीरावणस्वाघटेन इदं विष्णुर्विजक्रमे त्रेधानि ददे भजं समूढमस्य भागो सुरे स्वाहा ॐ पूर्णाहुतिमुक्तवान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथ इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते स्वागडेलं स्वाहा विघ्नेश्वर विघ्नेश्वर भगवान के भगवान विघ्नेश्वराय नमः. पशु उत्साह परिमित हिरण्यं तुभ्यमहं संप्रदते नमः. अयगाరు ఇచ్చేసారు. బ్రహ్మణ వరంతే దదామి బ్రహ్మాణం పూజయామి. అక్షతలు పట్టుకొని 3 ప్రదక్షిణాలు చేయాలి. ముందు మీ నలుగురు చేయండి, తర్వాత మిగతా వాళ్ళందరూ చేస్తారు. అగ్నేన గదమదా రాజే అస్మాన్ విశ్వాన్ దేవ వజనాన్ విద్వాన్ योद्युन्मध्यवराणमेनो भवजिष्ठान्ते नमवृत्तिं विधेम सकृते अग्ने नमः द्विस्ते नमः त्रिस्ते नमः चतुस्ते नमः पञ्चकृत्वस्ते नमः
सुतकृत्वस्ते नमः आसहस्रकृत्वस्ते नमः अपरिमितकृत्वस्ते नमः नमस्ते अस्तु मामाहि पुंसेः नमस्ते गार्हपत्याय नमस्ते चमणि स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं तेजः आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन ఓం నమ ఇది అది తీసుకొని ముఖానికి పెట్టుకోండి. అట్లాగే రెండు చెవులు పట్టుకోండి. గోత్రము పేరు చెప్పుకోండి. లోకా సమస్త సుఖినో భవంతు ఎస్ఎస్ గురించి పెట్టండి. మిగతా వాళ్ళందరూ కూడా జాగ్రత్తగా ప్రదక్షిణ చేయండి. క్లియర్